नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानाम् इष्टदे मातः अभिरामी नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि जगन्मातः अभिरामी नमोऽस्तुते। सुधागणेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानाम् इष्टदे मातः अभिरामी नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि जगन्मातः अभिरामी नमोऽस्तुते। सुधागणेश श्रीकान्ते शरणागतवत्सले आरोग्यं देहि मे नित्यम् अभिरामी नमोऽस्तुते। नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानाम् इष्टदे मातः अभिरामी नमोऽस्तुते। चन्द्रोदयं कृतवती ताटङ्केन महेश्वरी आयुर्देहि